ल दियो बाल्नुहोस् है अब। ओम स्थिरो भव विभङ्ग असुर भव भवार्ध्यरुवान्न पितुर्भव सुखदस्तमग्ने पुरीखबाण। अब दियोको पूजा गरौँ। जल अर्घ चढाउनुहोस्। जल चन्दन अक्षता फुलपाती चढाएर पूजा गर्नुपर्छ। ओम पृष्ठो दिवि पृष्ठो अग्नि पृथिव्यां पृष्ठो विश्वाहा ओखधिरा विवेशः वैश्वानरः सहसा पृष्ठो अग्निशनो दिवसरिखः पातु नक्तमा। नमस्तुनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ल अब दियोको प्रार्थना गरौँ। भो दीप देवरूपस्थं कर्म साक्षी विनकृत यावत् कर्म समाप्ति स्यात् तावत् तं सुस्थिरो भव। नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमस्तुते। वासनात् वासुदेवस्य वासितां भुवनात्रयं सर्वभूतनिवासोऽसि वासुदेव नमस्तुते। ॐ शुभं भवतु कल्याणम् आरोग्यं धनसम्पद मम पापविनाशाय दीपज्योति नमस्तुते।